मतांतरग्रस्तानां तत्र तेषां समरे परिकल्पिताः अपायाः विद्यन्ते इति मतस्य अपायाः मतांतरात् स्वमताच्च स्वमते प्रमुखानां स्थानादपि तस्य तस्य अपाय सूचना शंका अपाय अनुभूतिः अधुना अनुभूयते येन कारणेन संप्रदायस्य प्रगतिः प्रगतः अधुना तु नानुभूयते इति विषयः मतस्य अपायाः तस्मिन् विषये व्यामोह औषधं तु तत्र तत्त्वज्ञानमेव अत एव वास्तविक तत्त्वज्ञानेन भावी शिक्षकानां एवं भावी भास्कराणां भावी आचार्याणां एवं भावी समाजेषु विद्यमानानां कृते यदि अस्माभिः बीजवपनं सद्धर्मस्य सज्जनधर्मस्य वास्तविक याथात्म्य तत्त्व अवगाहनविषये यत्र वयमपि सुखी भवेम अस्मदीयाः सुखी भवन्ति अन्ये विद्यमानाः सकधर्मिनोपि अस्माभिः साकं तेऽपि सोदरत्वेन अत्र उषितुं शक्नुवन्ति तादृशी परिस्थिति ज्ञानेन सम्पादनीया ज्ञानं विना साधनेन धर्मेन नियमेन एवं बलात्कारेण अन्यैः उपायैः यद्यदस्माभिः क्रियते तत्सर्वं हूतं भस्मनि अत एव मतस्य आवश्यकता अधुना तु विद्यते मतद्वारा केनचन उक्तं मतद्वारा एव सर्वं सञ्जातं किमर्थं मतम् अधुना मया कथितं मतद्वारा यद् इदानीं विनष्टमस्ति तस्य जीर्णोद्धरणाय मतमेव अप्रश्यं भवति मतं विना न अन्येन उपायेन तस्य जीर्णोद्धारणं कर्तुं शक्यते इति एवं कृते अस्माकं सम्प्रदाये अस्माकं भारतदेशे तु बाह्यकुदृष्टिः इति मतद्विकस्थानं विद्यते स्थानानां वैविध्यं विद्यते तत्र एवं तत्र वेदस्य अङ्गीकारः अपौरुषेयत्व नित्यनिर्दोषत्वादि गुणैः समलङ्कृताः वेदाः प्रमाणानि इति यैः अङ्गीक्रियते ते सर्वे वैदिकाः वेदानाम् अङ्गीकारं विना ये तत्र तिरस्कुर्वन्ति वेदस्य प्रामाण्यं तादृशाः बाह्याः वेदान् अङ्गीकृत्यापि तस्मिन् विषये ब्रह्म जीव लोक साधन प्राप्त्यादि विषयेषु ये तत्र विभिन्नाः सन्ति ते सर्वे कुदृष्टयः इति मतखण्डनविषये विद्यते एवम् अस्माकं भारते राष्ट्रे चार्वाक एवम् आर्हत बौद्धेषु अपि सौत्रान्तिकमाध्यामिकवैभाषिकयोगाचार नैयायिकवैशेषिकसाङ्ख्ययोगपाशुपत भाट्टप्रभाकर एवं वेदान्तीनां दर्शने अपि अद्वैत द्वैत विशिष्टाद्वैत द्वैताद्वैत भावाद्वैत शुद्धाद्वैत अचिन्त्यभेदाभेद एवं श्रीकण्ठद्वारा शैवविशिष्टाद्वैत मतोपि मतमपि तत्र प्रारब्धम् इत्युक्ते तस्य कण्ठनमपि सञ्जातं श्रीकण्ठसमालोचनग्रन्थद्वारा शैवविशिष्टाद्वैतसमयः सम्प्रदायोपि तत्र केनचन आविष्कृतः श्रीकण्ठ नाम्ना एवं तत्र बहवः सम्प्रदायाः उच्यन्ते तत्र प्रमुखेषु सम्प्रदायेषु तत्र मतत्रयसमीक्षा इति अद्वैतद्वैत विशिष्टाद्वैतसम्प्रदायानां परिशीलनम् आचार्यवर्यैः अधुना अत्र कारितं तद्वयं तु श्रुतवन्त एव पुनः पुनः चर्वितचर्वचर्वण पिष्टपेषणवत् न वक्तुमिच्छामि परन्तु एतादृशैः कार्यक्रमैः वास्तविकतया अत्रत्यानां कृते तत्रत्यानां कृते दूरस्थानां कृते विमुखानां कृते किं कार्यं कथम् इतः परं गन्तव्यम् इत्यादिकम् अस्माभिः परिशील्य किञ्चित् कर्तव्यं तत्तु भाषणद्वारा भवेत् प्रकाशनद्वारा भवेत् एवम् ऐकान्तिक आचार्यशिष्य उच्चारण अनुच्चारण अध्यापन अध्ययनद्वारापि भवेत् यः कोऽपि उपायः मार्गः परन्तु इतः परं किं कार्यम् इत्यस्मिन् विषये पञ्चदशनिमिषाभ्यन्तरे वयं किञ्चित् व्यवहर्तुम् इच्छामः अनन्तरं मतानां कृते मया कथितं वायुमेन किमपि न वक्तुं शक्यते मया द्वैतीनां कृते वायुः प्रत्यक्षं ब्रह्म अस्ति वा न वा मम कृते तु प्रत्यक्षेण अनुभूयते वातशीतानुकूलतया साकं बीजनद्वयम् अपेक्षते मम पुरस्तात् आनुकूल्यं कल्पयामः एवम् अद्वैत द्वैत विशिष्टाद्वैतसमयः
विद्युत विजयनः चेत् हस्तविजयनमस्ति वा हस्तविजयनम् एकं पुस्तकं वा पत्रिका न न हस्तविजयनं किमपि न यदा प्रारब्धं सरस्वती अपि सेवां करोति न न न न न एव मन्तव्यं यदा पुस्तकस्य विजयनसेवा प्रारब्धा तदानीमेव विनष्टा जाता विद्या पत्रिका स्वीकर्तुं शक्यते पत्रिका स्वीक्रियते वास्तव सरस्वती नास्ति అది లేదు అది వద్ద చెప్తాను క్యాలెండర్ క్యాలెండర్ అద్వైత విషయే అపి కించిత్ అహం వక్తుమిచ్చామి అద్వైత శబ్దవిషయ అద్వైత శబ్ద అద్వైత భావ అద్వైత మతం అద్వైత ప్రసిద్ధి సర్వే అత్రత్యః అద్వైత శబ్దేనైవ ఇతి తత్ర వైదేశికానాం గ్రంథా అస్మాభిః పఠ్యతే ఫిలాసఫీ వేదాంతః ఇతి శబ్దమాత్రేణ పర్యాయత్వేన అత్ర అద్వైతమేవ జానంతి తే तादृशं प्रामुख्यम् अद्वैतशब्दस्य प्रसिद्धिरूपेण अस्माभिः दृश्यते दरीदृश्यते ग्रन्थेषु व्यवहारेषु एवम् अद्वैतभावः अन्यः अद्वैतशब्दः सामान्य अद्वैतशब्दः विद्यते किल एवम् अद्वैतभावः बहुषु प्रकरणेषु बहुत्र बहुधा दृश्यते एवं सामान्यतया अद्वैतभावः तत्र यस्य द्वितीयो न विद्यते सा तु अद्वितीयः अद्वैतस्य स्थानं तदपि भवितुमर्हति निःसमाभ्यधिकः एवम् उपनिषत्सु उद्घोष्यते न तत् समाभ्यश्चधिकश्च दृश्यते इति यतो निःसमाभ्यधिकः तस्मिन् विषये अपि अद्वैतशब्दस्य प्रयोगः कर्तुं शक्यते अनन्तरं प्रेमाधिक्यभावेन अद्वैतत्वं तु भावयितुं शक्यते च प्रेमाधिक्येन यत् तत्र सामान्यरूपे जनाः जल्पन्तस्सन्ति देहं तु द्वयमुच्यते परन्तु आत्मा तु एक एव इत्यादिकं यत् यैः प्रलभ्यते प्रजल्प्यते च एवं प्रेमाधिक्यभावेन औपचारिकभावेनापि अद्वैतस्य प्रयोगः दृश्यते अद्वैतस्य प्रयोगः औपचारिकभावेन एवं प्रेमाधिक्यप्रकरणेषु ఏం తు అత్ర అన్యత్ర ఏం చేయాలి మీరు వదలండి అది ప్రేమాధిక్య పారస్పర్య భావే అత్ర అద్వైత అద్వైతత్వం తత్ర భాతి ఏవ పారస్పర్య ఏం ఔపచారిక ప్రయోగేపి అద్వైతస్య ప్రయోగ దృశ్యతే ఏం శాస్త్రదృష్ట్యా ఉపదేశో వామదేవత్ ఇతి తత్ర బ్రహ్మసూత్రే విద్యతే యతః అహం మనురభవం అహం సూర్యోభవమితి శాస్త్రదృష్ట్యా యత్ర శ్రీ వైష్ణవ విహిష్టాద్వైత సంప్రదాయస్య ప్రధాన ప్రతితంత్రం తత్ర విద్యతే శరీర ప్రతిపాదక వాచకానాం శబ్దానాం శరీర పర్యంత పర్యవసనమితి గృహమిదం దృఢం విద్యతే ఇత్యుచ్యతే చేత్ తద్గృహస్య స్థూలం స్వరూపమేవ తత్ర ద్యోతేతి గృహం దృఢమితి చేత్ తత్ర నిర్మితం ఇదం భవనం దృఢం విద్యతే శోభనం విద్యతే ఇది వక్తుం శక్యతే ఆంగ్లభాషాపి వ్యవహరితే ద హౌస్ ఈస్ హ్యాపీ ద హోల్ హౌస్ ఈస్ హ్యాపీ తస్మిన్ ప్రకరణే యస్య అచేతన పదార్థస్య ఆనందాదయః నైవోపపద్యంతే తస్మిన్ ప్రకరణే తస్య గృహే నివసమానాః యే సంతి చేతన పదార్థాః తేషాం ద్యోతనం తేషాం ఉపపత్తి తత్ర అంగీక్రియతే ఇత్య సామాన్యతయా తత్ ప్రకరణం అనుసృత్య యత్ర యత్ర అహం శబ్దస్య అహం కృషోస్మి స్థూలోస్మి ఇత్యాది వ్యవహారేషు అహం శబ్ద శరీరవాచక అహం జానామి అహం తత్ర మోదే వయం మోదామహే ఇత్యాది ప్రకరణేషు ఆనందాది గుణాః न संभाव्यंते प्राकृते शरीरे इति तस्